ಆಂಧ್ರದ ನೆಲ್ಲೂರಿನಲ್ಲಿ ನಿನ್ನೆ 13ನೇ ವರ್ಷದ ಶಿವಪಾರ್ವತಿ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅದ್ದೂರಿಯಾಗಿ ನಡೆಯಿತು. ಟಿವಿ 5 ಹಿಂದೂ ಧರ್ಮಂ ವಾಹಿನಿಯಿಂದ ಆಯೋಜನೆಯಾಗಿದ್ದಂಥ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಮುಖ್ಯ ಅತಿಥಿಗಳಾಗಿ ಟಿಟಿಡಿ ಅಧ್ಯಕ್ಷ ಬಿಆರ್ ನಾಯ್ಡು ದಂಪತಿ, ಟಿವಿ 5 ಸಂಸ್ಥೆಯ ಎಂಡಿ ಬೊಲ್ಲಿನೇನಿ ರವೀಂದ್ರನಾಥ ಉಪಸ್ಥಿತಿ ಆಗಿದ್ರು. ಸಚಿವರು, ಶಾಸಕರು, ಸಂಸದರು, ಇತರ ಗಣ್ಯರು ಕೂಡ ಹಾಜರಾಗಿದ್ದರು. ಕೊಂಡಕಂಡ್ಲ ರಾಮಶರಣ್ ಶರ್ಮಾ ಗುರೂಜಿ ನೇತೃತ್ವದಲ್ಲಿ ರುದ್ರ ಹೋಮ ನಡೆಯಿತು. ನೆಲ್ಲೂರಿನಲ್ಲಿ ಬೀದಿಗಳಲ್ಲಿ ಶೋಭಯಾತ್ರೆ ವೈಭವ ಮನೆ ಮಾಡಿತ್ತು. 4 ಕಿಲೋಮೀಟರ್ವರೆಗೆ ನಡೆದಂಥ ಮೆರವಣಿಗೆಯಲ್ಲಿ ಕಲಾವಿದರಿಂದ ಕೋಲಾಟ, ನೃತ್ಯ ನಡೆಯಿತು. ದಾರಿ ಉದ್ದಕ್ಕೂ ಶಿವನಾಮ ಪಠಣೆ ಕೇಳಿಸ್ತಾ ಇತ್ತು. ಮಹಾದೇವನಿಗೆ ಹಾಲು, ಜೇನುತುಪ್ಪ, ಮೊಸರು, ವಿಭೂತಿ, ಸಗಣಿ, ಕೇಸರಿ ಹೂವುಗಳಿಂದ ರುದ್ರಾಭಿಷೇಕ ನಡೆಯಿತು. ಇನ್ನು ಶಿವ ಪಾರ್ವತಿ ಕಲ್ಯಾಣೋತ್ಸವಕ್ಕೆ ಭಾರಿ ಸಂಖ್ಯೆಯಲ್ಲಿ ಜನರು ಕೂಡ ಆಗಮಿಸಿದ್ರು. अरुण उदबभ्रुस्वमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखं हेडीमहे। असूयोपसर्पति नीलग्रीवो विलोहितः। शङ्कर गिरिजापति शोभे, शिव शङ्कर गिरिजापति शोभे, हर शोभे कर त्रिशूल डमरु, हर शोभे कर त्रिशूल डमरु, शङ्कर गिरिजापति शोभे, शिव शङ्कर गिरिजापति शोभे, अह शोभे व्याघ्राम्बर शोभे, अह शोभे व्याघ्राम्बर शोभे, गिरि शोभे गिरिजापति शोभे, गिरि शोभे गिरिजापति शोभे, शङ्कर गिरिजापति शोभे, शिव शङ्कर गिरिजापति शोभे, शिव शङ्कर టీవీ 5 హిందూ ధర్మం ఛానళ్లు పినాకిని నదీ తీరంలో నిర్వహిస్తున్న శ్రీ శివపార్వతుల కళ్యాణోత్సవానికి స్వాగతం, సుస్వాగతం. ఏ కార్యక్రమాన్నైనా కూడా జ్యోతి ప్రజ్వలనతో ప్రారంభించడం అనేది మన సంప్రదాయం. దీపం జ్యోతి పరబ్రహ్మ, దీపం జ్యోతి జనార్దన, దీపో హరతు మే పాపం, సంధ్యా దీపం నమోస్తుతే. దీపలక్ష్మికి నమస్కారం. ఈ ప్రదోష వేళలో మనం అందర కార్యక్రమంలో వేద పండితులతో మన టీవీ 5 హిందూ ధర్మం ఛానల్స్ అధినేత, తిరుమల తిరుపతి దేవస్థానాల చైర్మన్ మాన్య శ్రీ బిఆర్ నాయుడు గారు, అలాగే ఎండి గారు రవీంద్రనాథ్ గారు, వీసీ గారు సురేంద్రనాథ్ గారు, అలాగే టీవీ 5 కుటుంబం అంతా, అదేవిధంగా టీవీ 5 హిందూ ధర్మం ఛానల్స్ ఆస్థాన పండితులు బ్రహ్మశ్రీ కొడకండ్ల శ్రీరామ్ శరణ్ శర్మ గురువు గారి దంపతుల ఆధ్వర్యంలో వేద మంత్రాలతో జ్యోతి ప్రజ్వలన కార్యక్రమాన్ని మనమంతా కూడా వీక్షిస్తూ ఉన్నాము. మన ఈ అపురూపమైనటువంటి ఆధ్యాత్మిక కార్యక్రమం టీవీ 5 హిందూ ధర్మం ఛానల్స్ ఆధ్వర్యంలో జరుగుతున్న శ్రీ శివపార్వతుల కళ్యాణానికి ప్రప్రథమంగా జ్యోతి ప్రజ్వలన కార్యక్రమాన్ని వీక్షిస్తున్నాం. वेदः स नः पर्षतु दुर्गाणि विश्वानावे वसन्तन्दुरजात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचने कर्मफले सुजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुदरसुदरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति दुर्गान् विश्वा पोष्य पृथ्वी बहुला न उर्वे भवातोकाय तनयाय संयोः विश्वायिनो दुर्गः जातवेद सिन्धुन्न नावातुरुदादिपर्षि अग्नेय त्रिवन्मनसा गृणानो अस्माकं बोध्य। तनूनां पृतनाजितकं सहमानमग्रमग्निं हुमे परमा सधस्तादो स नः परदुर्गाण विश्वाक्षामद्देवो अधृतात्यग्निः प्रत्योषकमेध्याध्वरे सनाश्चहोतानव्यसत्सि स्वाञ्चाग्ने तनवं विप्रये स्वा स्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयि जोनिषक्तन्दवेन्द्रविष्णोरणसञ्चरेम నాగస్య పృష్టమభి సంవసానో వైష్ణవే లోక హిమాలయందాం. ముందుగా విఘ్నేశ్వర నృత్య నికేతన్.